శ్రీమద్ రామాయణంలో బాలకాండ డెబ్బై మూడవ సర్గ ఇది శ్రీ సీతారామ కళ్యాణ మహోత్సవ ఘట్టం ఈ పవిత్రమైన ఘట్టాన్ని నలభై రోజులు ప్రతిరోజు వింటే తప్పకుండా ఇంట్లో వివాహాది శుభకార్యములు జరుగుతాయి తమంత తాము పారాయణం చేసుకున్నా సరే లేకపోతే ఇది వింటూ చక్కగా చదువుకున్నా సరే సకల శుభాలు జరుగుతాయి కొంచెం ఆవుపాలలో బెల్లం కానీ పటిక బెల్లం కానీ వేసి నివేదన చేసి ఎవరు పారాయణం చేశారో వాళ్ళు స్వీకరిస్తే మంచిది బాలకాండ డెబ్బై మూడవ సర్గ వాల్మీకి రామాయణం రామలక్ష్మణ భరత శత్రుఘ్నుల మహోత్సవములో ఎస్ దివసే రాజా చక్రే గోదానముత్తమం తస్మిస్వసే సూరో ఇవాన్ పుత్ర కేకయరాజస్య సాక్షాత్ భరతమాతుల దృష్ట్వా చ కుశలం राजानम् इदमब्रवीत् केकयाधिपति राजा स्नेहात् कुशलमब्रवीत् येषां कुशलकामोऽसि तेषां सम्प्रत्यनामयं स्वश्रियं मम राजेन्द्रा द्रष्टुकामो महीपतिः तदर्थमुपयातोऽहम् अयोध्यां रघुनन्दन श्रुत्वा त्वहमयोध्यायां विवाहार्थं तवात्मजान् मिथिलामुपयातां स्तु त्वया सह महीपते त्वरयाभ्युपयातोऽहम् द्रष्टुकामः स्वशुःसुतम् अथ राजा दशरथः प्रियातिथिमुपस्थितम् दृष्ट्वा परमसत्कारैः पूजार्हं समपूजयत ततस्तामुषितो रात्रिं सह पुत्रैर्महात्मभिः प्रभाते पुनरुत्थाय कृत्वा कर्माणि कर्मवित् ऋषींस्तदा पुरस्कृत्या यज्ञवाटमुपागमत युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः भ्रातृभिः सहितो रामः कृतकौतुकमङ्गलः वसिष्ठं पुरतः कृत्वा महर्षीनपरानपि नपरानपि पितुः समीपमाश्रित्य तस्थौ भ्रातृभिरावृतः वसिष्ठो भगवानीत्या वैदेहमिदमब्रवीत् राजा दशरथो राजन् कृतकौतुकमङ्गलैः पुत्रैः नरवरश्रेष्ठा दातारम् अभिकाङ्क्षते दातृप्रतिगृहीतृभ्यां सर्वार्थाः प्रभवन्ति हि स्वधर्मं प्रतिपद्य कृत्वा वैवाह्यमुत्तमम् इत्युक्तः परमोदारो वसिष्ठेन महात्मना प्रत्युवाच महातेजा वाक्यं परमधर्मवित् कः स्थितः प्रतिहरोमि कस्याज्ञा सम्प्रतीक्ष्यते स्वगृहे को विचारोऽस्ति यथा राज्यमिदं तव कृतकौतुकसर्वस्व वेदिमूलमुपागताः मम मुनिश्रेष्ठा दीप्ता वह्नेरिवाक्षिषः सज्जोऽहं त्वत्प्रतीक्षोऽस्मि वेद्यामस्यां प्रतिष्ठितः अविघ्नं कुरुतां राजा किमर्थमवलम्बते तद्वाक्यं जनकेनोक्तं श्रुत्वा दशरथस्तदा प्रवेशयामासुतान् सर्वान् ऋषिगणानपि ततो राजा विदेहानां वसिष्ठमिदमब्रवीत कारयस्व ऋषे सर्वं ऋषिभिः सह धार्मिका रामस्य लोकरामस्य क्रियां वैवाहिकीं विभो तथेत्युक्त्वा तु जनकं वसिष्ठो भगवान् ऋषिः विश्वामित्रं पुरस्कृत्या सतानन्दं च धार्मिकं विधिवत् वेदीं कृत्वा महातपाः अलं चकारतां वेदिं, वेदिं गन्धपुष्पैः समन्ततः सुवर्णपालिकाभिश्च छिद्रकुम्भैश्च साङ्कुरैः अङ्कुराढ्यैस्सरावैश्च धूपपात्रैः स धूपकैः शङ्खपात्रैः स्रुवैः सृग्भिः पात्रैरर्घ्याभिपूरितैः लाजपूर्णैश्च पात्रीभिः अक्षतैरभिसंस्कृतैः दर्भैः समैस्समास्तीर्य विधिवन्मन्त्रपूर्वकम् अग्निमाधाय वेद्यां तु विधिमन्त्रपुरस्कृतं जुहावाग्नौ महातेजा वसिष्ठो भगवान् ऋषिः श्रीसीतारामकल्याणमहोत्सवघटं ततः सीतां समानीया सर्वाभरणभूषितां समक्षमग्नेः संस्थाप्य राघवाभिमुखे तदा अब्रवीजनको राजा कौसल्यानन्दवर्धनम् इयं सीता मम सुता सहधर्मचरितवा प्रतीच्छैनां भद्रं ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्राजा मन्त्रपूतं जलं तदा साधु ऋषीणां वदतां तदा देवदुन्दुभिनिर्घोषः पुष्पवर्षो महानभूत् एवं दत्त्वा तदासीतां मन्त्रोदकपुरस्कृताम् अब्रवीज्जनको राजा हर्षेणाभिपरिप्लुतः लक्ष्मणागच्छ भद्रं ते ऊर्मिळाम् उद्यतां मया प्रतीच्छपाणिं गृह्णीष्व मा भूत्कालस्य पर्ययः तमेव मुक्त्वा जनको भरतम् चाभ्यभाषत गृहाणपाणिं माण्डव्याः पाणिना रघुनन्दन शत्रुघ्नं चापि धर्मात्मा अब्रवीज्जनकेश्वरः श्रुतकीर्त्वा महाबाहो पाणिं गृह्णीष्व पाणिना सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तुकाकुत्स्था मा भूत्कालस्य पर्ययः जनकस्य वचः श्रुत्वा पाणीन् पाणिभिरस्पृशन् पानी चत्वारस्ते चतस्रूणां वसिष्ठस्य मते स्थिताः अग्निं प्रदक्षिणीकृत्य वेदीं राजानमेव च ऋषींश्चैव महात्मानः सभार्या रघुसत्तमाः यथोक्तेन तदा चक्रुर्विवाहं विधिपूर्वकं पुष्पवृष्टिर्महत्यासीत् अन्तरिक्षात् सुभास्वरा दिव्यदुन्दुभिनिर्घोषैः गीतवादित्रनिस्वनैः ननृतुश्चाप्सरस्सङ्घा गन्धर्वाश्च जगुः कलं विवाहे रघुमुख्यानां तदद्भुतमधृस्यता ईदृशे वर्तमाने तु तो, तूर्योद्घुष्टनिनादिते त्रिदग्निं ते परिक्रम्य ओहुर्भार्या महोजसः अथोपकार्यां जग्मुस्ते स भार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् पर्षिसङ्घः स बान्धवः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे त्रिसप्तितमः सर्गः